पत्रे पुत्र परिवार समेत सत्यनारायण स्वामिनः मावाहयामि स्थापयामि पूजयामि नमस्करोमि ध्याना नमस्कारतानि कृत्वाहं लक्ष्मण गुरुः ध्यायेत्सरां गुणदीनां गुणात्मनामनित्सरा आलोकानाथं त्रिलोक्येनः कौस्तुभ्यालाभारदाहिताः पीताम्बरनीलवर्णाः श्रीयोच्चान्तभूषिताः गोविंद गोकुलानंद ब्रह्मेण पूजिता सत्यनारायण स्वामी ध्यानान्दमर्पयामि मावाहयामि सहस्रीरुजा भूजादहत्काक्य सहस्रपाद तपोभिं विश्वदा ऋत्वा अद्य दुष्वरकाङ्गलं ज्योतिर्नाशान्ता सर्वलोकात्मा विश्वनाय योगिरन्धाय गङ्गाना साङ्गं सायुधं सवाहनं जपनमस्काराय धूत्वा विष्णुमावाहयामि स्थापयामि पूजयामि पुरुषे वेदं सर्वं यद्भूतं नित्यमवियुदां तत्श्रीराणाय धर्मेण आदरोति कल्पेन दुष्कृता सिंहादिनन्दर्वमुद्राः वित्रयणः विचित्राः प्रभो गृहाणि लक्ष्मीधरणे समन्विताः सत्यनारायण स्वामिनेन रत्नसिंहासनान्तमर्पयामि वाद्यम् एतावानः समाहिवातो जाजाकृतभूतपादोस्य पादोस्य समर्पयामि नमस्करोमि आगम्य प्राणानागम्यः दीपाराधनेन गृहीत्वा दीपं ज्योतिपरब्रह्मादीपं ज्योतिपराजनादीपीजं प्रतिगृष्टदाम्यति दीपं प्रज्वाल्यः आगवात्तादु देवानां कामनात्तान्तुरागिता प्रगण्डानां गुह्यात् देवतो भगवतो अहोरान्तरेण गृहीत्वा भगवता देवता प्रजातेन आदित्यमुक्तो नमस्करोमि भगवन्तेन समर्पयामि नमस्करोमि दीपाराधनेन गृहीत्वा भगवन्तादाहितुरुतो आदम्य प्राणानादम्या केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः नीलराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शङ्करेशाय नमः वासुदेवाय नमः रज्जुम्नाय नमः मणिरुद्राय नमः गुरुतोत्तमाय नमः मधुसूदनाय नमः सिंहाय नमः मत्तुदाय नमः जनार्दनाय नमः वेद्राय नमः सपने लेमन इधर ना వేరే దానిలో కొంచెం ఉమ్మ తీసుకొని వచ్చిన వాళ్ళందరికీ గుడ్డుపెట్టుకోవాలి నింపాలి భగవంతేన విజ్ఞాప్య ఆదమ్య ప్రాణానాదమ్యః దేవతాభ్యో నమో నమః భగవంతేన సమర్పయామి यो वा शिववत्सुतेन दाप्या भवन्तदावाः कुशारिते एवारदादस्मा अरङ्गस्य वारः यस्य क्षामारदिन्वते आपो झारयान्तः अपवित्रो वा आदर्वाङ्गास्तप्रवहिस्मरे तुण्डरीगायदाक्षन्तपभाषन्तरेणान्दुजिः मुतमुषु भगवन्तेन विज्ञाप्यः तरंगा शुद्ध जलानि निक्षिप्य जय रुचे होता है